एक मंत्र हम बता देते हैं, दुनिया में कोई भी कर ले कुछ भी हो सकता है, ऐसी कृपा हो जाती भगवती की, कुछ भी जी। उस मंत्र को आप कर सकते हैं। एक रोटी लेना है जी। ठीक है ना, गेहूं का आटा, जी जी उसमें थोड़ा सा चने का आटा मिलाना, उसको बिर्रा कहते हैं मध्य प्रदेश में भी, यहाँ जो भी बोलते हैं। जी जी गेहूं और चने का आटा मिला के जी एक रोटी बनाई, उसके ऊपर घी लगाया, जी उस पर शक्कर ऐसी रख दी, जी और शारदा मैया, देवी मैया, जो भी आपके घर में हो, जी उनके सामने इसको रोटी को रखना है। जी अब क्या करना है, भगवती के सामने रोटी रख दी, जी उसके बाद हम वेद की ऋचा बता रहे हैं, उस वेद की ऋचा का पाठ करें। करना तो चाहिए 1000 बार रोज, नहीं कर सके तो 100 कर लें, 51 कर लें। अविद्यानामन्तिस्तिमिरमहिरोद्दीपन करी, जड़ानाम चैतन्यश्नक्मकरन् सुरुज्झरी, दरिद्राणाम चिंतामणि गुण्डिका जन्म जलधो, निमग्नानाम दंष्टामुर्रिपुवराहस्य भवन्ति। ये वेद की ऋचा। वेद की ऋचाएं आज भी भगवान राम के तीर, भगवान राम का जो बाण जाता था ना, किसी कोई की ताकत नहीं रोकने की, कोई नहीं। हमने खुद अपनी आंखों से देखा, हम किसी व्यक्ति के लिए नर्मदा जी किनारे रात में अनुष्ठान कर रहे थे, लगभग 2:30-3 बजे रात की बात, लगातार जी जान लगाए बैठे थे उसको बचाने के लिए, और हमने देखा अपनी आंखों से, ध्यान में देखा, जाप करते में महामृत्युंजय कर रहे थे, और हमारी विधि कुछ अलग ही रहती। बियाबान जंगल में 4-6 लोग हम लोग बैठे और हम जाप कर रहे, सब लोग बैठे हाथ जोड़े। रात में हमने देखा कि श्री राम जी ने धनुष बाण चढ़ाकर उसको सीने में, छाती में मारा, और ये बात है लगभग 3 बजे के आसपास, 2:30-3 बजे की, और वो व्यक्ति 3:45 बजे नागपुर में खत्म हो गया हार्ट अटैक से। उसके लिए हम अनुष्ठान करें, तो हमने पा लिया, ये समझ लिया कि राम जी जो चाहेंगे वही होगा, किसी की चतुराई नहीं चलेगी जी। तो ये हमने अनुभव किया। तो राम जी के बाण की तरह कुछ प्रयोग हैं, कुछ विद्याएं, जी इसका बड़ा जोरदार प्रभाव, आपको इसको करना चाहिए। जी विद्या प्राप्ति के लिए विशेष मंत्र। जी जी तो जो वेद की ऋचाएं हैं वो भगवान राम के बाण की तरह चलती हैं। जी। तो इस वेद की ऋचा का रोज पाठ करें, देवी जी की पूजन आरती करें, वह रोटी इसको खिला दें, जी 9 दिन खिला दो। अगर 10वें दिन ये तोता जैसा टाए टाए ना बोलने लगे तो कहना 10वें दिन, 11वां दिन नहीं लगेगा, जी जी करके देखो। लेकिन 1000 मंत्र रोज हो जाएं तो उससे बहू से बोलना कर ले तो बहुत अच्छी बात, जितना बने कर लो। पंडित जी, मैं मेरी जगह पत्नी कर सकती है? कोई भी कर दे, अगर जब कोई नहीं करता, इसको भी समझे, भ्रम तोड़ें, पत्नी ना करे तो कोई अच्छे पंडित जी हों जो तंबाकू ना खाएं। हाँ। एक मंत्र हम बता देते हैं, दुनिया में कोई भी कर ले कुछ भी हो सकता है। अविद्यानामन्तिस्तिमिरमहिरोद्दीपन करी, जड़ानाम चैतन्यश्नक्मकरन् सुरुज्झरी, दरिद्राणाम चिंतामणि गुण्डिका जन्म जलधो, निमग्नानाम दंष्टामुर्रिपुवराहस्य भवन्ति। अविद्यानामन्तिस्तिमिरमहिरोद्दीपन करी, जड़ानाम चैतन्यश्नक्मकरन् सुरुज्झरी, दरिद्राणाम चिंतामणि गुण्डिका जन्म जलधो, निमग्नानाम दंष्टामुर्रिपुवराहस्य भवन्ति। अविद्यानामन्तिस्तिमिरमहिरोद्दीपन करी, जड़ानाम चैतन्यश्नक्मकरन् सुरुज्झरी, दरिद्राणाम चिंतामणि गुण्डिका जन्म जलधो, निमग्नानाम दंष्टामुर्रिपुवराहस्य भवन्ति। अविद्यानामन्तिस्तिमिरमहिरोद्दीपन करी, जड़ानाम चैतन्यश्नक्मकरन् सुरुज्झरी, दरिद्राणाम चिंतामणि गुण्डिका जन्म जलधो, निमग्नानाम दंष्टामुर्रिपुवराहस्य भवन्ति। अविद्यानामन्तिस्तिमिरमहिरोद्दीपन करी, जड़ानाम चैतन्यश्नक्मकरन् सुरुज्झरी, दरिद्राणाम चिंतामणि गुण्डिका जन्म जलधो, निमग्नानाम दंष्टामुर्रिपुवराहस्य भवन्ति। अविद्यानामन्तिस्तिमिरमहिरोद्दीपन करी, जड़ानाम चैतन्यश्नक्मकरन् सुरुज्झरी, दरिद्राणाम चिंतामणि गुण्डिका जन्म जलधो, निमग्नानाम दंष्टामुर्रिपुवराहस्य भवन्ति। अविद्यानामन्तिस्तिमिरमहिरोद्दीपन करी, जड़ानाम चैतन्यश्नक्मकरन् सुरुज्झरी, दरिद्राणाम चिंतामणि गुण्डिका जन्म जलधो,
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति
अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपूवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी
दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन् सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणि गुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो
निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति अविद्यानामन्तिस्तिमिरमहिरोद्दीपनकरी जडानां चैतन्यश्नक्मकरन्सुरुज्झरी दरिद्राणां चिन्तामणिगुण्डिका जन्मजल्धो निमग्नानां दंष्टामुर्रिपुवराहस्य भवन्ति